इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। राष्ट्रपतिः 20-द्विसहस्रवर्षाय पद्मपुरस्काराणि दत्तवान्। शास्त्रीयगायकेन छन्नूलालमिश्रेण सह अरुणजेटली, जॉर्ज फर्नाण्डीजः, सुषमा स्वराजश्च पद्मविभूषणेन विभूषिताः। प्रधानमन्त्री महाराष्ट्रे द्वयोः राजमार्गयोः पंक्तिचतुष्टयात्मककरणस्य निर्माणकार्यस्य आधारशिलाम् अस्थापयत्। राष्ट्रव्यापी सूच्यौषधीकरण अभियानान्तर्गतं 8.5 कोट्योत्तर 1 अर्बुदात् अपि अधिकानि सूच्यौषधानि साम्प्रतं यावत् जनेभ्यः प्रदत्तानि। स्वस्थतामितिश्च सम्प्रति 98.24 मिता अस्ति। तमिलनाडुप्रदेशे राष्ट्रिय आपदामोचनबलस्य 4 दलानि नियुक्तानि। अस्मिन् सन्दर्भे प्रधानमन्त्री प्रदेशस्य मुख्यमन्त्रिणा साकं वार्तां कृतवान्। अपि च देशस्य विभिन्नेषु भागेषु 4-दिवसीय छठ पूजा इत्याख्यायाः सूर्यषष्ठेः आयोजनानि अद्यारभ्य समारब्धानि। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानता अपि। इदानीं वार्ताः विस्तरेण। राष्ट्रपतिः 20-द्विसहस्रवर्षाय पद्मपुरस्काराणि दत्तवान्। अरुणजेटली, जॉर्ज फर्नाण्डीजः, सुषमा स्वराजश्च मरणोपरान्ते पद्मविभूषणेन सम्मानिताः। अद्य राष्ट्रपतिभवने आयोजिते कार्यक्रमे शास्त्रीयगायकः छन्नूलालमिश्रश्च पद्मविभूषणेन विभूषितः। बैडमिण्टन क्रीडिका PV सिन्धु च पद्मभूषणसम्मानेन सम्मानिता। अद्य ये च पद्मश्री सम्मानेन सम्मानिताः तेषु महिला हॉकी दलनेत्री रानी रामपालः, गायकः अदनान सामी, ICMR इत्यस्य पूर्वप्रमुखः डॉ रमन गंगाखेडकरः, एयर मार्शलः डॉ पद्म बंदोपाध्यायः, पर्यावरणविज्ञः हिम्मतराम भम्भूः, चलच्चित्रीयतारिका कंगना रनौतः, सरिता जोशी इत्यादयश्च सन्ति। केन्द्रप्रशासनेन 20-द्विसहस्रतमवर्षस्य गणतन्त्रदिवसस्य पूर्वसन्ध्यायां 1,40,100 पद्मपुरस्काराणां घोषणा कृता आसीत्, यत्र 7 पद्मविभूषणानि, 16 पद्मभूषणानि, 18,100 च पद्मश्री पुरस्काराणि आसन्। अद्य प्रधानमन्त्री महाराष्ट्रे द्वयोः राजमार्गयोः पंक्तिचतुष्टयात्मककरणस्य निर्माणकार्यस्य आधारशिलाम् अस्थापयत्। आभासीयमाध्यमेन समायोजिते कार्यक्रमे श्रीनरेन्द्रमोदी सन्तश्री ज्ञानेश्वर महाराज पालकी मार्ग राष्ट्रिय राजमार्ग संख्या 65-900 सन्तश्री तुकाराम पालकी मार्ग राष्ट्रिय राजमार्ग संख्या 65-900 G इत्यस्य च विस्तारकार्यस्य आधारशिलाम् अस्थापयत्। राजमार्गम् उभयतः श्रद्धालूनां सौकर्याय पालकीपथस्य अपि व्यवस्था भिन्नतया विधास्यते। अवसरेऽस्मिन् श्रीमोदी उक्तवान् यत् भगवतः विठ्ठलस्य कृपानुकम्पया एव अन्यैः श्रद्धालुभिः समं योजितोऽस्मि इति। नान्यः एषः भगवतः दिव्यानुकम्पामतिरिच्य अन्यः कारणेन भवितुं शक्नोति। राष्ट्रव्यापी सूच्यौषधकरण अभियानान्तर्गतं 8.5 कोट्योत्तर 1 अर्बुदादपि अधिकानि सूच्यौषधानि साम्प्रतं यावत् जनेभ्यः प्रदत्तानि। विगत 24 होरासु प्रायशः 11,500 च नूतनानि कोविड प्रकरणानि आराष्ट्रे पुष्टिंगतानि। स्वस्थतामितिश्च सम्प्रति 98.24 मिता अस्ति। विगतासु 24 होरासु 2,13,000 जनाः स्वस्थीभूय गृहं प्रत्यागताः। आराष्ट्रे सक्रियप्रकरणानां संख्या साम्प्रतं 1,50,000 न्यूना वर्तते। 1,60 कोटितोऽधिकानि च परीक्षणान्यपि साम्प्रतं यावत्
सन्ति विहितानि। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। 16,100,कोटितोऽधिकानि कोविडरोधि सूच्यौषधानि राज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च निःशुल्कतया केन्द्रप्रशासनेन प्रदत्तानि। स्वास्थ्यमन्त्रालयः उक्तवान् यत् 15,कोटितोऽधिकानि सूच्यौषधानि साम्प्रतमपि अप्रयुक्तानि राज्यानां केन्द्रशासितप्रदेशानां च पार्श्वे सन्ति अवशिष्टानि। तमिलनाडुप्रदेशे राष्ट्रिय आपदामोचनबलस्य 4 दलानि नियुक्तानि। अस्मिन् सन्दर्भे प्रधानमन्त्री मुख्यमन्त्रिणा साकं वार्तां कृतवान्। ध्यातव्यमस्ति यत् तमिलनाडौ पूर्वोत्तरीय चक्रवातं द्रुतगत्या प्रवहति। अनेन कारणेन राज्ये अतिवृष्टिः भवति। ऋतुविज्ञानविभागेन सम्भावना प्रकटिता यत् श्वः बंगाल की खाड़ी इत्यस्य जलक्षेत्रस्य दक्षिणी पूर्वीय क्षेत्रे अल्पभारस्य आशंका वर्तते। एतदर्थम् आगामि दिनद्वयं यावत् उत्तरी तटीय क्षेत्रे अतिवृष्टेः सम्भावना विभागेन प्रकटिता। तत्रैव प्रधानमन्त्री ह्यः राज्यस्य मुख्यमन्त्रिणा साकं वार्तां कृत्वा सहायतायै आश्वासनं दत्तवान्। श्री स्टॉलिनेन आपदानियन्त्रणाय अधिकधनराशेः प्रबन्धनस्य च अनुरोधः कृतः। यतो हि तमिलनाडु राज्येन कोरोनामहामारीकाले एव आपातकोषस्य उपयोगः कृतः आसीत्। देशस्य विभिन्नेषु भागेषु चतुर्दिवसीय छठ पूजा इत्याख्यायाः सूर्यषष्ठेः आयोजनानि अद्यारभ्य समारब्धानि। बिहारसहित देशस्य विभिन्नेषु भागेषु चतुर्दिनं यावत् आयोज्यमानायाः लोक आस्थायाः महापर्वणः छठ पूजायाः शुभारम्भः अद्य नहाय खाय इत्यनेन सह अभवत्। एतेषु दिनेषु छठव्रतिनः सूर्योपासनाम् आचरन्ति। अद्य प्रातः श्रद्धालवः पवित्रासु नदीषु स्नानं कृतवन्तः। श्वश्च खरना भविष्यति। शुचितायाः समर्पणस्य च उत्सवोऽयं पृथिव्यां जीवनस्य आधारभूतस्य सूर्यस्य उपासना वर्तते, यो हि सर्वेषां मनेच्छाः पूरयति। बिहारप्रदेशस्य च वातावरणं सम्प्रति भक्तिभावभरितैः गीतैः गुञ्जायमानं वर्तते। राष्ट्रपतिः श्रीरामनाथकोविन्दः राष्ट्रपतिभवने अस्य मासस्य 11 दिनांके 150तमस्य राज्यपाल उपराज्यपाल अधिवेशनस्य अध्यक्षतां करिष्यति। राष्ट्रपतेः अध्यक्षतायाम् इदं चतुर्थं सम्मेलनं भविष्यति। अस्मिन् अधिवेशने राज्यानां केन्द्रशासितप्रदेशानां च राज्यपालाः उपराज्यपालाः च भागं ग्रहीष्यन्ति। एतदतिरिच्य प्रधानमन्त्री उपराष्ट्रपतिः केन्द्रीयगृहमन्त्री च अवसरेऽस्मिन् उपस्थिताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्रमोदी भारतीय जनता पार्टीति दलस्य वरिष्ठनेतुः लालकृष्ण आडवाणीवर्यस्य जन्मदिवसावसरे शुभकामनाः दत्तवान्। असौ श्रीमतः आडवाणीवर्यस्य दीर्घायोः स्वस्थजीवनस्य च कामनामपि अकरोत्। अत्रान्तरे श्रीमोदी उपराष्ट्रपतिना रक्षामन्त्रिणा राजनाथसिंहेन अमितशाहेन भाजपाध्यक्षेण च साकं आडवाणीवर्यस्य निवासस्थानं गत्वा तस्मै शुभकामनाः दत्तवान्। प्रधानमन्त्री नरेन्द्रमोदी गतसायं नवदिल्ल्यां भारतीय जनता पार्टीति दलस्य राष्ट्रिय कार्यकारिण्याः उपवेशनस्य समापनसत्रं समबोधयत्। असौ अवदत् यत् एतत् दलं केनचित् परिवारेण न अपितु साक्षात् जनतया सम्बद्धम् अस्ति। सेवासंकल्पसमर्पणानि अस्य मान्यताः सन्ति। अन्ते क्रीडावार्तासु टेबल टेनिस क्रीडायां स्लोवेनियादेशे लॉस्को नगरे आयोजिता WTT कॉन्टेण्डर स्पर्धाशृंखला मनिका बत्रा अर्चना गिरीश कामथयोः भारतीय महिला युगलेन विजिता। उभाभ्यां प्यूर्टो रिको देशस्य मेलानी डियाज एड्रियाना डियाजयोः युगलं 11-3, 11-8, 12-10 इत्येतैः अंकान्तरालैः पराजितम्। इति वार्ताः।